ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यं ग्रन्थं पठन्तः स्मः। प्रकरणस्य ग्रन्थस्य अस्य गतपाठे तद्धितप्रकरणम् अस्माभिः उपसंहृतं। तद्धितप्रकरणे अपि तद्धितप्रकरणस्य अन्तिमस्य स्वार्थिकप्रकरणस्य तत्र 19 पाठः, अन्तिमः पाठः अस्माभिः तत्र उपसंहृतः। तत्र तस्मिन् 19 पाठे सर्वादौ अस्माभिः सूत्रं पठितं संख्यायाश्च गुणान्तायाः इति। तत्र तस्य सूत्रस्य अर्थः दृष्टः। नाम गुणान्ता या संख्या वर्तते तद् वाचकात् शब्दात् अथवा गुणान्तसंख्या शब्दात् तत्र क्रियः योगे कृषौ डाच् प्रत्ययः भवति। द्विगुणा करोति क्षेत्रम् इति उदाहरणं साधितं। तस्य क्षेत्रकर्मकं द्विगुणं कर्षणं करोति इत्यर्थः अपि दृष्टः। ततः समयाच्च यापनायाम् इति तत्र सूत्रम् अस्माभिः पठितं। कृषौ इति तु तत्र निवृत्तं भवति, यापनार्थारम्भः सामर्थ्यात्। ततः तत्र क्रियों योगे डाच् स्यात् इति सूत्रस्य अर्थः दृष्टः। समया करोति इति उदाहरणं दृष्टं। तस्य च उदाहरणस्य कालं यापयति इति अर्थः अस्माभिः दृष्टः। ततः परं सपत्रनिष्पत्रादतिव्यथने इति सूत्रम् अस्माभिः पठितं। तत्र बालमनोरमामतानुसारम् अतिव्यधने इत्यपि पाठान्तरम् अत्र भवति इति तेन सह धकारयुक्तः एव पाठः तत्र स्वीकृतः। सपत्रा करोति मृगं, सपुङ्खशरप्रवेशेन सपत्रं करोति इत्यर्थः तस्य दृष्टः। निष्पत्रा करोति सपुङ्खस्य शरस्य अपरपार्श्वे निर्गमनात् निष्पत्रं करोति इति चापि तत्र अर्थः दृष्टः। अतिव्यधने किम् इति प्रत्युदाहरणं तत्र दृष्टं। सपत्रं निष्पत्रं वा करोति भूतलं, तत्र अतिव्यधनं किमपि नास्ति इति कृत्वा तत्र अयं डाच् प्रत्ययः न भवति इति। ततः सूत्रं पठितं निष्कुलान् निष्कोषणे इति। निष्कोषणार्थे गम्यमाने निष्कुल इति शब्दात् अपि डाच् प्रत्ययः भवति इति अर्थः तत्र दृष्टः। निष्कुला करोति दाडिमं, निर्गतं कुलम् अन्तरवयवानां समूहः यस्मात् तत् निष्कोषणं भवति। निर्गतं कुलम् कुलम् अर्थात् अन्तरावयवानां समूहः यस्मात्, एवं खलु। तादृशं तत्र तादृशः अर्थः अत्र उदाहरणस्य भवति इति। बहुरीहौ विद्यमानात् निष्कुलशब्दात् डाच् प्रत्ययः भवति इति अर्थः। निष्कुला करोति इति उदाहरणं सिद्ध्यति इति पठितं। तदनन्तरं सुखप्रियादानुलोम्ये इति सूत्रं पठितं। सुखशब्दात् प्रियशब्दात् च आनुलोम्ये अर्थे गम्यमाने डाच् प्रत्ययः भवति। क्रियः योगे सुखा करोति प्रिया करोति इति उदाहरणद्वयम् अस्माभिः साधितं। तत्र अनुकूलाचरणेन आनन्दयति गुरुवादीन् इति तत्र अर्थः अस्माभिः दृष्टः। ततः दुःखात् प्रातिलोम्ये इति सूत्रम् अग्रे अस्माभिः पठितं। दुःखा करोति स्वामिनम् अर्थात् पीडयति इति च अर्थः तस्य दृष्टः। ततः शूलात् पाके इति अग्रे सूत्रम् अस्माभिः पठितं। शूला करोति मांसम् इति उदाहरणं तस्य दृष्टं। शूलेन पचति इति तस्य अर्थः भवति इति तत्र अर्थः दृष्टः। ततः सत्यादशपथे इति सूत्रं पठितं। सत्यशब्दात् अशपथे अर्थे गम्यमाने तत्र डाच् प्रत्ययः भवति। सत्या करोति भाण्डं मणिक् इति तत्र पठितं। ततः
तस्य अर्थः दृष्टः क्रेतव्यम् इति तथ्यं करोति इत्यर्थः। शपथे तु सत्यं करोति विप्रः इति प्रत्युदाहरणं दृष्टं। मद्रात् परिवापणे इति अन्तिमं सूत्रं पठितं। परिवापणे अर्थे गम्यमाने तत्र मद्र इति शब्दात् डाच प्रत्ययः भवति। मद्रा करोति इति तत्र उदाहरणं साधितं। तत्र परिवापणं नाम तदेव, नाम अस्य अर्थः भवति उदाहरणस्य। यद्यपि परिवापणार्थः तत्र भवति, परन्तु परिमापणं किम् अर्थात् माङ्गल्यमुण्डनं, माङ्गल्यमुण्डनेन संस्करोति इति तस्य अर्थः। नाम चौलकर्मादिषु यथा मङ्गलार्थं मुण्डनं क्रियते तद् करोति इति भावः। ततश्च भद्रा चेति वक्तव्यम् इति वार्तिकं तत्रैव पठितं। भद्रा करोति इति तत्र दृष्टम् उदाहरणम्। अर्थः तु प्राग्वदेव भवति इत्युक्तं। पुनः प्रत्युदाहरणे तत्र उक्तं, नाम परिवापणार्थः यत्र नास्ति तत्र तु मद्रं करोति भद्रं करोति इति उदाहरणद्वयं तत्र सम्भवति। ततः स्वार्थिकप्रकरणस्य समापनम् अत्रैव अस्माभिः कृतम्। अयञ्च तद्धितेषु स्वार्थिकप्रकरणस्य अन्तिमः 19 पाठः तत्र अस्माकं क्रमे सम्पन्नः। अधुना तावत् वयम् अग्रिमं प्रकरणं प्रविशामः। अग्रिमं प्रकरणं भवति, तत्र कथयति ग्रन्थकारः, अथ द्विरुक्तप्रकरणम् इति। प्रकरणस्यास्य अस्माकं क्रमे प्रथमः पाठः अधुना तावत् आरब्धः भवति। अस्मिन् प्रथमे पाठे अस्माभिः विशिष्टाः काश्चन व्यवस्थाः ज्ञातव्याः वर्तन्ते। यथा वयं पश्यन्तः स्मः एव, द्विरुक्तप्रकरणं द्विः उक्तं द्विरुक्तम् एवं खलु। यत्र कस्यचित् शब्दस्य वारद्वयं कथनं जायते कस्मिंश्चित् अर्थविशेषे तद् द्विरुक्तं भवति, अथवा तादृशम् इदं प्रकरणं द्विरुक्तप्रकरणं भवति इति। इदं प्रकरणं तथा शब्दाधिकारप्रकरणवत् अथवा स्त्रीप्रत्ययप्रकरणं, कारकप्रकरणम् अथवा तद्धितप्रकरणवत् अतिविशालप्रकरणं तु नास्ति। परन्तु अत्र ये विषयाः उक्ताः वर्तन्ते तेऽपि उपयोगिनः भवन्ति। किञ्च अस्य प्रकरणस्य समाप्तौ सिद्धान्तकौमुद्याः पूर्वार्धमपि सम्पन्नं भवति। तच्च वयं सर्वान्ते एकवारं पुनः स्मरिष्यामः। अस्तु, कथयति व्याख्याता, अथ द्विरुक्तप्रकरणम्, अर्थात् द्वित्वप्रकरणम् अधुना आरब्धं भवति। एतादृशं द्वित्वप्रकरणमेकं 6ठाध्याये अपि वर्तते। एवं किल, येन द्वित्वादीनि विधानानि क्रियन्ते तस्य द्वित्वस्य कश्चन विषयः अस्माभिः तत्र सन्धिप्रकरणे अथवा तत्र प्रसङ्गानुरोधेन सः विषयः दृष्टः स्पृष्टः। परन्तु एषा तु नाम अयं तु 8माध्यायः भवति। 8माध्यायस्य प्रथमपादस्य प्रथमः एव च पादः तत्र भवति। तस्य प्रथमस्य पादस्य प्रथमम् एव च सूत्रमत्र अस्माभिः पठनीयं वर्तते, सर्वस्य द्वे इति। सर्वस्य इति षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। द्वे इति प्रथमाविभक्तेः द्विशब्दस्य नित्यद्विवचनान्तं रूपं भवति। एवं किल।
मूले उच्यते इत्यधिकृत्य, व्याख्याता अपि तत्र इङ्गितं कुर्वन्नस्ति। इत्यधिकृत्य नाम अयम् अधिकारः वर्तते, अधिकारसूत्रम् इदं वर्तते। कथयति अग्रे, द्विर्वचनविधयः अनुक्रंस्यन्ते इति शेषः। नाम इतः अग्रे द्विर्वचनविधयः, नाम कस्य कस्य शब्दस्य द्वित्वं कस्मिन् कस्मिन् अर्थे भवति इति अग्रे वक्ष्यते। अपि च प्रकृतसूत्रे सर्वस्य इत्यनेन कः अर्थः गतः भवति, अवगतः भवति इत्यपि अचिरेण तत्र नित्यवीप्सयोः इति सूत्रव्याख्यानवेलायां कथयिष्यति व्याख्याता। समीचीनं। किञ्च सर्व इति शब्दः अस्ति, सर्वादिगणे पठितः प्रसिद्धः, वयं जानीमः। तस्य षष्ठी अस्ति अत्र। अतः सर्वस्य इति स्वं रूपं शब्दस्य शब्दसंज्ञा इति नियमात् किं सर्वादिगणे प्रथमः यः सर्वशब्दः तस्य एव द्वित्वम् एतेन सूत्रेण भवति इति अर्थः अत्र अस्ति वा, अथवा भिन्नः एव कश्चन अर्थः अस्य सर्वशब्दस्य वर्तते वा इति चेत् भिन्नः एव अर्थः अस्ति। सर्वशब्दस्य स्वस्य एव रूपम् अत्र न गृह्यते, एवं खलु। वस्तुतः स्वस्य रूपं न गृह्यते इत्येव वक्तव्यम्। एवकारः मया न योजनीयः। आम्, यदा सर्व इति शब्दस्य द्वित्वं कदाचित् विवक्षितं भवति तदा कदाचित् आम् अस्तु, प्रसङ्गवशात् सः सर्वशब्दः तत्र उपतिष्ठते, वयं तस्य द्वित्वं कुर्मः। परन्तु अत्र सर्वशब्देन तु यावत् पदं वर्तते अथवा शब्दस्वरूपं किञ्चन वर्तते, तस्मिन् विद्यमानानि यावन्ति अपि वर्णस्वरूपाणि तानि सर्वाणि अपि द्वित्वं प्राप्नुयुः इति। इति तत्र अग्रे मूले एव अर्थः एषः स्पष्टः भविष्यति। सद्यः तु अयम् अधिकारः वर्तते, अधिकारसूत्रमिदं भवति। इतः आरभ्य अर्थात् अष्टमाध्यायस्य प्रथमपादस्य प्रथमपादादारभ्य तत्र अग्रे एकः अधिकारः आरभ्यते। पदस्य तावत् पर्यन्तम् अस्य सूत्रस्य अधिकारो भवति। कस्य? सर्वस्य। द्वे। तर्हि पश्यन्तु, इदं तावत् अष्टमाध्यायस्य प्रथमपादस्य प्रथमं सूत्रं। यावत् पर्यन्तमस्य अधिकारो भवति तत् सूत्रं भवति पदस्य। अस्य एव पादस्य षोडशं सूत्रं तद् भवति पदस्य इति। एवं खलु। अतः एतेषु पञ्चदशसु सूत्रेषु यः कोऽपि अर्थः वा यः कोऽपि शब्दः वा उक्तः वर्तते, कस्मिंश्चित् अर्थविशेषे कश्चन शब्दः वा उक्तः वर्तते, तस्य शब्दस्य सर्वस्यापि द्वे अर्थात् द्वित्वं भवति। एवं खलु। यथा पचति इति कश्चन शब्दः अस्ति, अग्रे वक्ष्यते, तस्य अन्त्यस्य इकारस्य एव द्वित्वं भवतु इति न, अथवा अन्त्ययोः तकारेकारयोः एव द्वित्वं भवतु इत्यपि न। परन्तु समग्रस्यापि पचति इति वर्णसमुदायस्य द्वित्वं भवतु। प अ च अ त ऐ इ
अस्मिन् पदे विद्यमानाः सर्वेपि वर्णाः द्वित्वं प्राप्नुयुः पचति पचति नाम समग्रं युगपद् द्वित्वं प्राप्नुयात् प प अ अ च च अ अ त त इ इ एवं रीत्या न एवं न परन्तु समग्रं पदमेव तत्र सर्वमपि सर्वस्यापि द्वित्वं युगपद् भवतु इति भावः अत्र वर्तते अस्मिन् विषये अग्रे कथयिष्यति अन्येपि अत्र केचन विशेषाः वर्तन्ते ये च विशेषाः अस्माभिः अनुपदमेव पठिष्यन्ते सम्यक् अस्तु एतावद् उक्त्वा अत्र सद्यः अधिकं न उक्त्वा अग्रिमं सूत्रं कथयति नाम अर्थविधायकं सूत्रम् अधुना कथयति नाम कस्मिन् अर्थे सर्वस्य द्वे भवितुम् अर्हतः इति अथवा तत्र द्वित्वं भवितुम् अर्हति कस्मिन् अर्थे तदर्थम् अर्थविधानम् अग्रे उच्यमानं वर्तते तच्च अधुना अस्माभिः अत्र पठनीयं वर्तते अग्रे सूत्रं वर्तते नित्यवीप्सयोः इति चतुर्थम् अत्र प्रकरणे इदं सूत्रं भवति तत्र इतः पूर्वं मध्ये सूत्रद्वयं भवति तस्य परमां रेडितं नाम इदं द्वितीयं सूत्रं भवति तच्च अस्माभिः पूर्वं पठितम् अनुदात्तञ्च इति च यत् सूत्रं वर्तते तत् सूत्रं स्वरविषयकं भवति एवं खलु कौमुद्याञ्च तद् अग्रे स्वरसन्दर्भे एव अग्रे पठिष्यते एवं किल ततः तत्र उक्तमेव सूत्रे एकमेव पदं भवति अत्र का विभक्तिः इति चेत् सप्तमी विभक्तेः द्विवचनम् अत्र भवति विग्रहः तु नित्यञ्च वीप्सा च नित्यवीप्से तयोः नित्यवीप्सयोः इति एवं रीत्या विग्रहः अत्र क्रियते इतरेतरयोगद्वन्द्वः च समासः अत्र भवति सूत्रस्य अर्थः द्रष्टव्यः वर्तते ततः पूर्वं सूत्रस्य अर्थोपयोगिनः कांश्चन विषयान् कथयन्नस्ति व्याख्याता तेऽपि अस्माभिः श्रोतव्याः नित्यशब्देन नित्यत्वं विवक्षितं नाम प्रकृते नित्यशब्देन नित्यत्वं तत्र आभीक्ष्ण्यम् इति अग्रे व्याख्यास्यते तदेव नित्यशब्देन नित्यत्वं विवक्षितं तच्च आभीक्ष्ण्यम् इति भाष्यम् नित्यत्वं नाम नित्यशब्देन नित्यत्वं तत्र नित्यत्वार्थः अत्र ग्राह्यः सत्यं परन्तु तत्र तन्नाम तेन नित्यत्वेनापि नाम कीदृशं नित्यत्वं पदार्थाः नित्याः भवन्ति ईश्वरः नित्यः वर्तते आकाशं नित्यं वर्तते तादृशं नित्यं वा अथवा किम् अत्र नित्यत्वं नाम कस्मिन् अर्थे उक्तं वर्तते तर्हि तस्य इतोपि अग्रे अर्थः उच्यते भाष्ये तदेव कथयति तच्च आभीक्ष्ण्यम् इति भाष्यम् नित्यत्वम् अत्र आभीक्ष्ण्यम् इति विवक्षितं भवति आभीक्ष्ण्यं नाम पौनः पुण्यं पुनः पुनः तद् नित्यत्वं भवति तद् आभीक्ष्ण्यं भवति आभीक्ष्ण्यं नाम नित्यत्वं भवति नित्यत्वं नाम नित्यम् इत्यस्मात् अर्थः स्वीक्रियते सम्यक् पौनः पुण्यं
इति अर्थः आहत्य ज्ञातः, तस्य इतोपि स्पष्टता उदाहरणे भविष्यति। इदानीं का नाम वीप्सा? आम्, इतः पूर्वम् आभीक्ष्ण्यम् व्याख्यात्रा तु आभीक्ष्ण्यविषये तावदेव उक्तम्। इतोपि उदाहरणसन्दर्भे कदाचित् इतोपि विस्तरेण कथयिष्यति। तत्र अस्माभिः अत्रैव स्पष्टता कर्तव्या। नाम आभीक्ष्ण्यम् इत्यनेन तत्र क्रियायाः या आवृत्तिः वर्तते, तस्याः क्रियावृत्तेः नित्यतायाः प्रतीतिः विवक्षिता, प्रतीतिः जायते। नाम तादृशी नित्यता, तत्र क्रियायाः नित्यता तत्र विवक्षिता भवति। अर्थात् अविच्छेदप्रवाहेन क्रियायाः जायमानत्वं, यत्र मध्ये यः कोऽपि विच्छेदः न स्यात्। एवं खलु? नाम कस्मिंश्चित् कालविशेषे सा क्रिया अनवरतं सम्पद्यमाना भवेत् इति तत्र अभिप्रायः विवक्षितः भवति। एवं किल? तत्र एतद् अस्माभिः उदाहरणसमये अपि स्मर्तव्यं भवति, बुद्धौ च स्थापनीयम्। अग्रे कथयति व्याप्तुमिच्छा वीप्सा इति। इतोपि स्पष्टीकरोति, व्याप्तिप्रतिपादनेच्छा। व्याप्तिः अर्थात् सम्पूर्णतया कश्चन सम्बन्धविशेषः। अथवा व्याप्तिप्रतिपादनस्य या इच्छा भवति सा वीप्सा इति भवति। एवं खलु? सा च प्रयोक्तिधर्मः। व्याप्ति नाम व्याप्तुमिच्छा वीप्सा इति अर्थः कुतः आगतः? कः अत्र धातुः भवति, कः च प्रत्ययः इति चेत् आप्लु इति धातुः भवति। आप् धातुः, तस्य सन्नन्तमिदं रूपं भवति। एवं खलु? तच्च सन्नन्तप्रकरणे स्पष्टीभविष्यति। ईप्सिततमं कर्म, कर्तुरीप्सिततमं कर्म, तत्र किञ्चित् अस्माभिः उक्तमासीत्। तत्र सन्नन्तात् क्तान्तं वर्तते, अत्र तु सन्नन्तं स्त्रियाम् उक्तं वर्तते वीप्सा इति। वि उपसर्गपूर्वक आप् धातोः सन्नन्तप्रयोगः एषः भवति। आप् धातुः व्याप्त्यर्थे भवति, आप्लु व्याप्तौ। अतः व्याप्तुमिच्छा वीप्सा व्याप्तिप्रतिपादनेच्छा इत्युच्यते तत्र। सा च प्रयोक्तृधर्मः। व्याप्तेः प्रतिपादनस्य या इच्छा वर्तते, सा इच्छा प्रयोक्तरि विद्यमानः कश्चन धर्मविशेषः एव भवति। एवं खलु? कथयति व्याप्तिरेव तु शाब्दबोधविषयः इति भाष्यस्वरसः इति। नाम प्रकृते द्वित्वानन्तरं काचित् व्याप्तिः, कश्चन व्याप्तिविशेषः अत्र अवबुद्धः भवति, ज्ञातः भवति इति भाष्ये तत्र प्रतिपाद्यते। अग्रे कथयति तथा च नित्यव्याप्त्योः इत्येव सुवचं। नाम सूत्रार्थः नित्यव्याप्त्योः इत्येव उच्यते चेत् इतोपि स्पष्टतरत्वं भवति, विषयः स्पष्टतां प्राप्नोति। एवं खलु? कथयति व्याप्तिश्च कार्त्स्येन सम्बन्धः, नाम सम्पूर्णतया सम्बन्धः, समग्रतया कश्चन सम्बन्धः। कथमयमर्थः स्वीक्रियते? नाम कार्त्स्येन सम्बन्धः कथयति उपसर्गबलात्। नाम वीप्सा इत्यत्र यः वि उपसर्गः अथवा व्याप्तिः इत्यत्र अपि आप्तिः इति वि उपसर्गपूर्वकतया व्यवह्रियते सः। एवं खलु?
अग्रे कथयति पदस्य इति अधिकरिष्यमाणम् इह अपकृष्यते। पश्यन्तु, षोडशं सूत्रं वर्तते किं पदस्य, एवं किल, सः अपि एकः अधिकारः एव वर्तते, परन्तु अत्र अर्थानुरोधेन तस्य अत्र अपकर्षणं, नाम तस्य अग्रे वर्तते परन्तु अत्र इतः एव आरभ्य तस्य अपि अर्थः अत्र उपस्थितः भवति, नाम तस्य अत्र सम्बन्धः भवति। एतादृशानि विरलानि एव स्थलानि अस्माभिः अष्टाध्याय्यां दृष्टानि वर्तन्ते। इदं तु बृहत् स्थलं वर्तते। प्रथमम् इदं सूत्रम्, अन्तिमं तत्र षोडशञ्च पदस्य इति सूत्रं, ततः पदस्य इति स्वीकुर्मः इत्येवमेव किल। यतोहि ततः पूर्वं मध्ये पदस्य इति तु नागच्छति। कथं सूत्राणि वर्तन्ते? परेर्वर्जने प्रसमुपोदः पादपूरणे उपर्यध्यध्यतः सामीपे वाक्यादेरामन्त्रितस्यासूयासन्मतिकोपकुत्सनभर्त्सनेषु एकं बहुव्रीहिवत् आबाधे च कर्मधारयवदुत्तरेषु प्रकारे गुणवचनस्य अकृच्छ्रे प्रियसुखयोरन्यतरस्यां यथा स्वे यथा यथं द्वन्द्वं रहस्यमर्यादावचनव्युत्क्रमण यज्ञपात्रप्रयोगाभिव्यक्तिषु पदस्य पदात् तत्रैव वर्तते। षोडशं सूत्रमेव वर्तते पदस्य। ततः अत्र अपकर्षणं भवति। अग्रे कथयति सूत्रार्थे पदस्य इत्यस्य श्रवणं भविष्यति। तत् कथं? ततः अपकृष्य तत्र ततः अपकृष्य अत्र स्वीक्रियते इति भावः, अथवा अपकर्षणेन अत्र स्वीक्रियते। अग्रे कथयति सर्वस्य इति स्थानषष्ठी। सर्वस्य इति तु स्थानषष्ठी भवति, नाम सर्वस्यापि स्थाने इति अर्थः। अग्रे कथयति द्वे इति तु आदेशसमर्पकम् इति। द्वे इति पदं यद् सूत्रे वर्तते, क्व सर्वस्य द्वे, पूर्वम् अधिकं न उक्तवान् सर्वस्य द्वे इत्यस्य सूत्रस्य विषये। सः अधिकारः अस्ति तावदेव उक्त्वा अधुना अग्रे अत्र कथयन्नस्ति। नाम अत्र सूत्रस्य अर्थः कथं कथं लभ्यते इति कृत्वा सर्वस्य द्वे इत्यस्य विषये अपि उपयोगिनः विषयान्, सर्वस्य द्वे इति सूत्रस्य सम्बन्धिनः अपि उपयोगिनः विषयान् अधुना अत्र कथयन्नस्ति। ते च सूक्ष्मतया बुद्धौ धारणीयाः, यतोहि अग्रिमेषु द्वित्वविधानेषु तेषाम् अपेक्षा भवति। तर्हि द्वे अर्थात् द्वित्वं यद्वर्तते तत्तु आदेशसमर्पकम्। कथयति अग्रे तस्य च शब्दरूप इति, नैव तस्य च शब्दरूपे इति विशेष्यम् अर्थात् लभ्यते। नाम द्वे, किं द्वे इति चेत् शब्दरूपे द्वे अथवा द्वे शब्दरूपे इति एतादृशं द्विवचने विद्यमानं शब्दरूपे इति विशेषणम् अर्थाकाङ्क्षावशात् लभ्यते। नाम द्वे के भवितुमर्हतः? अत्र द्वे शब्दशास्त्रमस्ति इदम्, एवं खलु। अत्र पाकशालायां किमपि गृञ्जनद्वयं तु नास्ति यद्द्वे भवेत्, ययोः द्वित्वं भवेत्, अथवा द्वयोः गृञ्जनयोः पाकं करिष्यामि इति तु नास्ति। इदं तु शब्दशास्त्रं वर्तते। अतः शब्दरूपं किञ्चन द्वयम् अत्र भवति, अथवा द्वे इत्यस्य शब्दरूपे इति विशेष्यम् अत्र अर्थात् लभ्यते। कुतः? शब्दानुशासनप्रस्तावात्। अस्माभिः शब्दस्य अनुशासनमत्र क्रियमाणं वर्तते, एवं किल। शब्दानाम् अनुशासनम् अस्माभिः क्रियमाणं वर्तते। अतः द्वे नाम के? शब्दरूपे एव।
ते च शब्दरूपे स्वरूपतः अर्थतश्च अन्तरतमे पदे इति स्थानेन्तरतमपरिभाषया लभ्यते इति। एवं खलु। नाम प्रसङ्गे सति सदृशतम एव आदेशः भवति इति खलु अस्माभिः पठ्यते। सर्वविधे अपि आदेशे पूर्वं प्रसङ्गे सति सदृशतम एव आदेशो भवति इति पठ्यते। तर्हि प्रकृतेपि स एव भावः। पश्यन्तु, ते च शब्दरूपे नाम एकस्य कस्यचित् शब्दस्य सर्वस्य स्थाने द्वे शब्दरूपे ये भवतः ते पश्यन्तु स्वरूपतः अर्थतश्च नाम स्वरूपद्वारा अर्थद्वारा च अन्तरतमे पदे नाम तयोः द्वयोः तदेव स्वरूपं स एव च अर्थः भविष्यति यत् स्वरूपं यश्च अर्थः स्थानीभूतस्य कस्यचित् शब्दरूपस्य वर्तते यस्य स्थाने इदं द्वित्वं जातम् अथवा जातं भवति अथवा द्वित्वं क्रियते। एवं खलु। कथयति इति स्थानेन्तरतमपरिभाषया लभ्यते। स्थानेन्तरतमः इति परिभाषाद्वारा तादृशः सः अर्थः अत्र प्राप्तः भवति इति भावः। ततश्च अग्रे कथयति नाम आहत्य सूत्रार्थः कथमत्र फलितः भवति तत् सरलार्थमादौ कथयति, तदनन्तरं मूलं प्रति नेष्यति। कथयति ततश्च पौनः पुण्ये कार्त्स्न्ये च गम्ये। नित्यत्वम् अर्थात् पौनः पुण्यम् अर्थात् आभीक्ष्ण्यं कार्त्स्न्ये च गम्ये। कार्त्स्न्यं नाम समग्रता, वीप्सा, व्याप्तिप्रतिपादनेच्छा, कृत्सनावयवविशिष्टस्य पदस्य। कृत्सनावयवविशिष्टस्य, कृत्सनं नाम समग्रम्, अवयवः नाम तस्य भागाः। नाम समग्रावयवसहितस्य नाम पदस्य यावन्तोऽपि अवयवाः वर्तन्ते तदवयवसहितस्य पदस्य अर्थतश्च नाम तस्य पदस्य सर्वेपि अवयवाः तु द्वित्वं प्राप्स्यन्ति एव, अर्थोऽपि तत्र नाम अर्थः अपि तेषु तस्मिन् द्वित्वे भविष्यति। अर्थतश्च शब्दतश्च नाम अर्थतश्च शब्दतश्च नाम अर्थतः अपि शब्दतः अपि अन्तरतमे द्वे पदे भवतः। अन्तरतमे नाम सदृशतमे द्वे पदे भवतः इति फलितं। नाम एतादृशः अर्थः तत्र लब्धो भवति। सम्यक्। नाम यस्य द्वित्वं विधेयं, यस्य शब्दस्य स्थाने द्वित्वादेशः कर्तव्यः, तस्य शब्दस्य यद्रूपं यश्च अर्थः तदेव रूपं तत्र तस्य स्थाने आगतयोः द्वयोः पदयोः भविष्यति। स एव च अर्थः तयोः द्वयोरपि भविष्यति, यः अर्थः स्थानीभूतस्य शब्दस्य भविष्यति इति। एवं खलु। कथयति तदभिप्रेत्य आह नाम तमाशयम् अभिप्रेत्य अग्रे आह कथयति किम् आभीक्ष्ण्ये वीप्सायां च द्योत्ये इति। मूले सूत्रार्थः द्रष्टव्यः। आभीक्ष्ण्ये अर्थात् पौनः पुण्ये, वीप्सायां च द्योत्ये अर्थात् कार्त्स्न्ये च गम्यमाने अथवा व्याप्तिप्रतिपादनेच्छायां गम्यमानायाम्। इतोपि स्पष्टता उदाहरणे भविष्यति। द्योत्ये पदस्य द्विर्वचनं स्यात्। पदं यद् वर्तते तस्य द्विर्वचनं स्यात् नाम तस्य स्थाने द्वित्वादेशः भवति इति भावः। तत्सदृशमेव सादृश्यं च अर्थगतं स्वरूपगतं च तत्र स्वीकरिष्यते। समीचीनम्। अग्रे कथयति व्याख्याता तत्र द्विर्वचनं स्यात् एतस्मिन् विषये कञ्चन विषयं कथयन्नस्ति, कञ्चन विशेषं कथयन्नस्ति। कथयति द्योत्यञ्च द्योत्या च द्योत्यम् तस्मिन् इत्यर्थः।
द्योत्यञ्च द्योत्या च, द्योत्या इत्यपि वर्तते। द्योत्यम् आभीक्ष्ण्यं, द्योत्या वीप्सा इति अर्थः। नाम आभीक्ष्णे इति कथयति, वीप्सायाम् इति कथयति, पुनः द्योत्ये इति एकवचनं प्रयुङ्क्ते। कथमेवं? मूले सूत्रार्थे अथवा आभीक्ष्णे वीप्सायाञ्च द्योत्ययोः इति वा वक्तव्यं, यतोहि विषयद्वयम् अस्ति। आभीक्ष्ण्यमिति एकः विषयः, वीप्सा इति अपरः विषयः। एवं वा न वा? तर्हि कथम् एवमुच्यते इति चेत् तदेव द्योत्यञ्च द्योत्या च, द्योत्यं तस्मिन्, नाम तस्मिन् द्योत्ये इत्यर्थः। नाम अत्र एकशेषः वर्तते। द्योत्ये इत्यत्र एकशेषो वर्तते। कथमिति चेत् नपुंसकमनपुंसकेनैकवचनस्यान्यतरस्याम् इति नपुंसकैकशेषः एकत्वञ्च। नाम नपुंसकस्य एकशेषः भवति। इदञ्च सूत्रमस्माभिः पूर्वं पठितं वर्तते एकशेषप्रकरणे। एकत्वञ्च, अपि च एकत्वमपि तत्र भवति। सम्यक्। नित्यवीप्से च प्रकृतिगम्ये इति। नाम नित्यवीप्से, नित्यम् इत्यत्र नित्य, वीप्सा इत्यत्र वीप्सा इति अत्र प्रकृतिद्वयं विवक्षितं भवति। अथवा नित्यवीप्सा, नित्यं वीप्सा इति आभ्यां तत्र प्रकृतिद्वयं विवक्षितं भवति। द्विर्वचनं तु द्योतकं भवति। द्विर्वचनं यद् भवति तत्तु द्योतकं भवति। कथयति? सत्यपि प्रकृतेः द्वित्वे द्विरुक्तयोः प्रकृत्यनतिरेकात् इति बोध्यम् इति। नाम सत्यपि प्रकृतेः द्वित्वे, नाम प्रकृतेः द्वित्वे सत्यपि द्विरुक्तयोः, नाम वारद्वयम् उक्तयोः शब्दस्वरूपयोः प्रकृत्यनतिरेकात्, तत्र अतिरेकः भवति अतिशयः, भेदः वा, प्राधान्यम् अथवा आधिक्यं वा। एवं किल? प्रकृतेः द्वित्वे सति तत्र द्विरुक्तयोः पदयोः अथवा द्विरुक्तयोः शब्दस्वरूपयोः प्रकृत्यनतिरेकत्वं भवति। नाम प्रकृतेः अर्थम् अतिरिच्य अतिरिक्तः अर्थः तत्र उपस्थितः न भवति। द्वित्वे सत्यपि इति भावः। नित्यार्थे नाम आभीक्ष्णे अर्थे गम्यमाने, वीप्सार्थे च गम्यमाने तत्र ययोः द्वित्वम् उक्तं वर्तते, तयोः द्वित्वकरणानन्तरं कश्चन अतिरिक्तार्थः तत्र उपस्थितः न भवति। न, प्रकृतेः यः अर्थः वर्तते अथवा यस्य द्वित्वम् उक्तं वर्तते तस्य एव अर्थः भवति। परन्तु द्वित्वे सति पौनःपुण्यं वा अथवा कार्त्स्न्यम् अर्थात् वीप्सार्थो वा इति तु ज्ञायते एव, यतोहि अनयोः अर्थयोः एव तत्र द्वित्वं भवति इति वर्तते। नित्यवीप्से प्रकृतिभ्याम् अत्र अवगते भवतः द्वित्वं यद् वर्तते तद्द्वित्वं तु तयोः तदेव, नाम आभीक्ष्ण्यस्य वीप्सायाः च द्योत्यं भवति द्वित्वं। तर्हि तदेव प्रकृतेः द्वित्वे सति, नाम यस्य द्वित्वं तत्र उक्तं वर्तते, इदानीं द्वित्वम् इति आदेशः, यस्य आदेशः वक्तव्यः सा प्रकृतिः भवति इति भावः। पचति इत्यस्य आदेशः वक्तव्यः, तर्हि पचति इति प्रकृतिः वर्तते, आदेशः तत्र विधेयः वर्तते, द्वित्वरूपादेशः अत्र वर्तते। अतः आदेशानन्तरमपि अस्याः पङ्क्तेः अयम् अभिप्रायः, सत्यपि प्रकृतेर्द्वित्वे द्विरुक्तयोः प्रकृत्यनतिरेकादिति भावः। नाम तत्र द्विरुक्तयोः द्वित्वं कृतं चेदपि तत्र
द्वित्वानन्तरं यद्रूपद्वयं लब्धं तद् प्रकृतेः अनतिरेकं करोति, अर्थात् अतिरेकं न करोति। किमपि भिन्नमेव अर्थमादाय पुरतः उपस्थापयति इति नास्ति। तद् आन्तरतम्यादपि तादृशः अर्थः लभ्यते एव इति उक्तमेव। समीचीनं। द्विर्वचनं स्यादिति अग्रे इङ्गितं करोति सूत्रार्थं प्रति। द्विर्वचनं स्यात् कथयति, द्वे पदे आदेशौ स्तः इत्यर्थः। तस्य एकः यः वर्तते तस्य नाम एकं यत् पदं तस्य सर्वस्यापि पदस्य स्थाने द्वे पदे तत्र आदेशभूते भवतः इति। एवं किल। ततः अग्रे कथयति, इतोपि कश्चन विशेषः अत्र वक्तव्यः अस्ति। तं विशेषं कथयन् अस्ति। किं तत्र अवयवयोः पदत्वं स्वतः सिद्धम्। एवं खलु। नाम अवयवभूतौ द्वौ कौ द्वित्वानन्तरम् अवयवद्वयं खलु लब्धम्। अवयवद्वयं नाम समग्रस्य शब्दस्य द्वित्वानन्तरं रूपद्वयं भवति खलु। तर्हि तस्य द्वित्वावच्छिन्नम् एकम् अवयवरूपं भवति, अपरं च एकं रूपं भवति। नाम द्वयोः समानतया दृश्यमानयोः किञ्चन रूपद्वयं भवति। तत्र उच्यमानं वर्तते। नाम तयोः अवयवयोः पदत्वं स्वतः सिद्धं, तयोरपि पदत्वमेव भवति इति। इदानीम् अत्र एवं न शङ्कनीयं यत् यस्याः प्रकृतेः स्थाने द्वित्वं विहितम् अथवा यस्य पदस्य स्थाने द्वित्वं विहितं पदं तु तदासीत्। एवं किल। यस्य स्थाने द्वित्वं विहितं पदं तु तदासीत्, परन्तु द्वित्वादेशानन्तरं यौ द्वौ लब्धौ अथवा ये द्वे लब्धे पदे किं तयोः अपि पदत्वं भवति वा, तदेव अत्र इदानीं विमर्शः प्रचलति। किं तत्र अवयवयोः पदत्वं स्वतः सिद्धं। कथयति, समुदायस्य तु पदद्वयात्मकस्य स्थानिवत्वात् सुबन्तत्वम्। समुदायस्य तु पदद्वयात्मकस्य नाम पदद्वयात्मकः यः समुदायः अधुना लब्धः वर्तते तस्य स्थानिवत्वात् सुबन्तत्वम्। आदेशः स्थानिवत् स्यात्। आदेशः कः? द्वित्वसमुदायः। पचति पचति एवं रीत्या यद् लब्धं, यः द्वित्वसमुदायः लब्धः वर्तते तस्य स्थानिवद्भावात् आदेशः स्थानिवत् स्यात्। स्थानी पदं वर्तते, स्थानिनि पदत्वधर्मः विद्यमानः वर्तते, अतः तत्र आदेशभूतः यः समुदायः वर्तते तत्रापि पदत्वधर्मः भवत्येव इति भावः। एवं खलु। कथयति, किमर्थम् एवं नाम लब्धस्य द्वित्वसमुदायस्यापि पदत्वं सम्पाद्यते। कुतः? किं प्रयोजनं? स्थानिवद्भावेन पदत्वं सम्पाद्यते, तत्र प्रयोजनं किञ्चन वर्तते वा इति चेत् वर्तते। कथयति, किं तेन अपचन् इत्यत्र ङमुट् अपचन् इति अस्ति। अपचन् इति पचधातोः लङि बहुवचनस्य क्रियापदं भवति। तर्हि अपचन् इत्यत्र तदेव सन्नच्युतः इत्यत्र ङमो ह्रस्वादजिगमननित्यम् इति भवन्तः स्मरेयुः। तत्र पदत्वस्य अपेक्षा भवति, तदा एव ङमुट् भवति, अन्यथा न भवति। सन्नि इति एकं पदं तत्र वर्तते, अच्युत् इति परं पदं वर्तते। एवं खलु। अतः अपचन् इत्यस्य द्वित्वं क्रियते नित्यवीप्सयोः।
तर्हि द्वित्वानन्तरमपि अनयोः पदत्वं तत्र तथैव तिष्ठति इति भावः। पदत्वं तिष्ठति इति कृत्वा एव तत्र ङमुडागमः अपि सम्भवति। अतः अपचन् अपचन् इति तत्र सिद्धं भवति। एवमेव वृक्षान् वृक्षान् इत्यत्र पदान्तस्य इति णत्वनिषेधः अथवा रामान् रामान्। वृक्षान् वृक्षान् इत्यत्र द्वित्वं क्रियते। वृक्षान् इति यदि पदत्वं न स्यात् द्वित्वसमुदायस्य, तर्हि वृक्षान् इत्यत्र नाम प्रथमः यः वृक्षान् इति वर्तते तत्र तस्य नकारस्य णत्वं स्यात्। केन? ऋवर्णान्नस्य णत्वं वाच्यं। वृक्षान् वृक्षान् इति अनिष्टं रूपं स्यात्। परन्तु स्थानिवद्भावेन यदा समुदायस्यापि पदत्वं नाम विद्यमानस्य पदत्वं प्रतिपाद्यते, नाम तत्र समुदाये अपि तस्य पूर्वभागः उत्तरभागः अनयोः द्वयोः अपि पदत्वं भवति इति यदा सिद्धान्तः प्रतिपाद्यते तदा पदत्वम् आश्रित्य विधीयमानानि कार्याणि अथवा निषेधाः तत्र प्रवर्तन्ते। अतः तत्र णत्वमपि न भवति। सम्यक्। इतोपि प्रयोजनं कथयति। अग्रे अग्रे इत्यत्र एङः पदान्तादति इति पूर्वरूपं च इत्यादीनि अवयवानां पदकार्याणि सिद्ध्यन्ति। अग्रे अग्रे इति वर्तते। पूर्वरूपं कुर्मश्चेत् अग्रे अग्रे एङः पदान्तात् अति, तत्र पदान्तत्वम् अपेक्षितं। यदि आदेशभूतस्य अस्य पदान्तत्वमेव नहि स्यात्, पदत्वमेव नहि स्यात्, पूर्वोत्तरावयवभूतस्य द्वयस्यापि पदत्वं यदि न स्यात्, तर्हि एङः पदान्तात् इत्यनेन पूर्वरूपमेव न स्यात्। पदान्ते एङः अविद्यमानत्वात्। अग्रे अग्रे इति पृथगेव तत्र वक्तव्यं। पदत्वमस्ति, अतएव अग्रे अग्रे इति इष्टं पूर्वरूपम् अपि तत्र लभ्यते। इत्यादीनि अवयवानां पदकार्याणि सिद्ध्यन्ति। नाम द्वित्वसमुदायस्य ये अवयवाः वर्तन्ते अथवा अवयवद्वयं यद् वर्तते तत्र पदकार्याणामपि सिद्धिर्जायते इति भावः। समीचीनं। ततः कथयति पुनः पुनरिति। अग्रे कश्चन विचारः पश्यामः। पुनः पुनरिति समुदायस्य पुनर् इति अव्ययं वर्तते। तत्र यः रेफः वर्तते तस्य रेफस्य विसर्गः भवति। यद्यपि सुप् ततोपि उत्पद्यते, परन्तु सुपः अव्ययादाप्सुपः इत्यनेन लोपः भवति। कुतः? यतोहि अव्ययमिदम्। अतः कथयति पुनः पुनरिति समुदायस्य स्थानिवत्वेन सुबन्तत्वात्। स्थानिवद्भावम् आश्रित्य सुबन्तत्वं भवति। भावे ष्यैन् प्रत्ययः क्रियते। यतः ष्यैन् तद्धितप्रत्ययः भवति। तद्धितप्रत्ययश्च सुबन्तादेव भवति, वा न वा? भावे ष्यैन् भवे ठञ् च, नाम भावे तत्र भवः इति वा, अथवा गुणकर्मणि ब्राह्मणादिभ्यः कर्मणि ष्यञ् च इति भावार्थकः ष्यञ् वा सा तद्धितेषु पठितः अस्माभिः विस्तरेण। भवे ठञ् अर्थात् भवार्थे ठञ् प्रत्ययः च पौनः पुण्यं पौनः पुनिकः इति च सिद्ध्यति। पौनः पुण्यं पौनः पुनिकः इति च सिद्ध्यति। एवं खलु? एतद् पदत्वकारणादेव किल सिद्ध्यति, अन्यथा कथं? कथयति द्वे उच्चारणे स्तः इत्याश्रयणे तु। द्वे केवले द्वे उच्चारणे एव स्याताम् इति एवं रीत्या अर्थं यदि कुर्याम, कथयति इत्याश्रयणे तु सर्वं पदं द्विः उच्चारयेत् इत्यर्थः फलितः स्यात्।
सर्वम् इत्यत्र अनुस्वारः योजनीयः, मम लुप्तः वर्तते यथा योजितः। अस्तु, सर्वं पदं द्विः उच्चारयेत् इति अर्थः फलितः स्यात्। कथयति, ततश्च पुनरित्येकस्य एव, पुनरिति इत्यत्र एकः यः वर्तते तस्य एव द्विः उच्चार्यमाणस्य पुनः पुनः इति आदेशत्वाभावेन स्थानिवत्व अप्रसक्तया सुबन्तत्वविरहात् तद्धितोत्पत्तिर्न स्यात् इति उच्यते। एवं खलु, यदि न तदेव द्वे उच्चारणे स्तः, नाम केवलम् उच्चारणद्वयं स्यात् तावदेव इति यदि अर्थं कुर्मः, तदा इदं सर्वम् उच्चार्यमाणं, इदं सर्वं चिन्त्यमानं वर्तते। सर्वं पदं यद् वर्तते तद् द्विः उच्चारयेत् इति अर्थः फलितः भवति। ततश्च तदेव कथयति, पुनः इति एकस्य एव, नाम तत्र पुनर् इति यः एकः वर्तते तस्य एकस्य एव द्विरुच्चार्यमाणस्य, नाम द्विः यस्य उच्चारणं क्रियमाणं वर्तते, पुनः पुनः इति आदेशत्वाभावेन, आदेशः न जातः, सः तु उच्चारणस्य एव विषयः तर्हि तिष्ठेत्। यदि द्वे उच्चारणे स्याताम् इत्येव अर्थः यदि क्रियेत, कथयति, पुनरिति आदेशाभावेन स्थानिवत्व अप्रसक्त्या, स्थानिवद्भावस्य नाम तत्र द्वित्वादेशः न तर्हि भविष्यति, सः तु उच्चारणगतविषयः एव तर्हि भविष्यति। उच्चारणस्य विषयः भिन्नः, प्रक्रियायां प्रतिपाद्यमानः विषयः भिन्नः। कथयति, स्थानिवत्वस्य अप्रसक्तया सुबन्तत्वविरहात्, नाम सुबन्तत्वमेव तत्र न स्यात्। यतः इदानीं द्वित्वम् उच्चारणविषयकं, परन्तु मूले तु तत्र एकः पुनर् इत्येव वर्तते। कथयति, तद्धितोत्पत्तिर्न स्यात्, नाम तद्धितस्य उत्पत्तिः एव तत्र न स्यात्। यतः एकस्य उच्चारणं क्रियमाणं वर्तते तावदेव, न तु आदेशत्वेन तौ द्वौ तत्र विधीयमानौ स्तः इति भेदः वर्तते। अतः द्वे उच्चारणे स्तः इति तु अर्थः अत्र न ग्राह्यः, परन्तु द्वे इति आदेशत्वेन प्रवर्तते इति भावः, नाम द्वित्वम् आदेशत्वेन अत्र प्रवर्तते। तदेव अग्रे कथयति, तस्मात् आदेशपक्षः एव श्रेयान् इत्यास्तान् तावत्। अतः प्रकृते सर्वस्य द्वे नित्यवीप्सयोः इत्यादिकं सर्वम् उच्चारणगतः विषयः भवति भोः। शास्त्रीयः विषयः अत्र, नाम शास्त्रीयप्रक्रियागतः विषयः अत्र कश्चन निर्वाह्यः इति नास्ति। इति चेत् इति भवद्भिः व्याख्यायते यदि, तर्हि इष्टानि रूपाणि न लभ्यन्ते। पौनः पुण्यं, पौनः पुनिकं, पौनः पुण्यं पौनः पुनिकः इत्यादिकं न लप्स्यते। अतः अत्र आदेशपक्षः एव आश्रयणीयः, स एव आश्रयितुं योग्यः आदेशपक्षः एव। इत्यस्ति। इति आस्तां तावत्, नाम एतावता अलम् अस्य सूत्रस्य समग्रस्यापि तत्र अर्थगतविवरणापेक्षया, यद्यपि अर्थस्तु अग्रेपि वर्तते, परन्तु किञ्चन विवरणम् एतावता विव्रीतं, तत् नाम एतावता किञ्चन विवरणम् उक्तं, किञ्चन विवरणं च अग्रे इतोपि उच्यमानं वर्तते, ज्ञातव्यं यदग्रे उच्यमानं वर्तते, सोऽपि मुख्यः विषयः। कथ्यते, आभीक्ष्ण्यं तिङन्तेष्विति, मूले पश्यन्तु, आभीक्ष्ण्यं तिङन्तेषु अव्ययसंज्ञककृदन्तेषु च। कथयति, आभीक्ष्ण्यं पौनः पुण्यम् इति पूर्वमुक्तं खलु। कथयति, तच्च इह प्रधानभूतक्रियायाः एव पौनः पुण्यं, पौनः पुण्येन काचित् क्रिया खलु जायते,
तत्रापि प्रधानभूतक्रिया या वर्तते तस्याः क्रियायाः विषये अत्र उच्यते। कथयति क्रियाप्राधान्यं च आख्यातेषु अस्ति इति प्रशंसायां रूपं क्षन्तव्यः प्रशंसायां रूपप् इति सूत्रे भाष्ये स्पष्टम्। नाम प्रधान नाम पौनःपुण्य आभीक्षणं पौनःपुण्यम् इत्युक्तं खलु। तच्च इह नाम पौनःपुण्यं यद् भवति तद् इह अत्र नाम अस्मिन् प्रसङ्गे द्वित्वप्रसङ्गे प्रधानभूतक्रियायाः एव नाम प्रधानभूता या क्रिया भवति तस्याः एव भवति इति भावः। एवं खलु। अयञ्च विषयः तदेव प्रशंसायां रूपपि इत्यत्र भाष्ये उक्तः वर्तते। क्रियाप्रधानञ्च आख्यातेषु अस्ति इति। आख्यातेषु तिङन्तेषु आख्यातः नाम तिङ् तेषु क्रियायाः प्राधान्यं भवति इति भावः। कथयति अव्ययकृत्स्वपि क्त्वातुमुन्नादिषु क्रियाप्राधान्यम्। अव्ययकृतः वर्तन्ते केचन कृतसंज्ञकप्रत्ययाः यैः अव्ययानि सम्पद्यन्ते। यथा क्त्वा वर्तते, गत्वा, पठित्वा, कृत्वा इत्यादीनि अव्ययानि सम्पद्यन्ते। तुमुन्नन्ताः वर्तन्ते पठितुं, गन्तुं, लेखितुं। त्वातुमुन्नादिषु क्रियाप्राधान्यं नाम क्रियायाः प्राधान्यं भवति। अव्ययकृतो भावे इत्युक्तेः अव्ययकृतः नाम अव्ययसंज्ञकाः ये कृतप्रत्ययाः वर्तन्ते ते भावे अर्थात् भावो नाम क्रिया नाम तत्र क्रियार्थः प्रधानः भवति इत्युक्तेः नाम एवं तत्र उच्यते। अग्रे कृत्सु वक्ष्यते अथवा तद्धितेषु वा इदम् उक्तं स्यात्। अग्रे कथयति तथा च तिङन्तेषु अव्ययसंज्ञककृदन्तेषु नाम मूले या पङ्क्तिः उक्ता वर्तते तिङन्तेषु अव्ययसंज्ञककृदन्तेषु च पौनःपुण्यनिमित्तकद्विर्वचनं नान्यत्र इत्यर्थः। पौनःपुण्यनिमित्तक यद्विर्वचनं वर्तते अर्थात् आभीक्ष्ण्यनिमित्तकं यद्विर्वचनं वर्तते तद् केषां तिङन्तानाम् अव्ययसंज्ञककृदन्तानामेव नान्यत्र। वीप्सागतं द्विर्वचनं तु अन्यत्रापि स्यात्। अयमपि सिद्धान्तः अत्र बुद्धौ स्थापनीयः। कथयति तथैवोदाहरति नाम आभीक्ष्ण्यविषये आदौ उदाहरणानि प्रस्तौति तदनन्तरं वीप्साविषये अपि उदाहरणानि प्रस्तौष्यन्ते। तथैव उदाहरणं प्रस्तौति किं पश्यन्तु। पचति पचति इत्यस्ति। भुक्त्वा भुक्त्वेति, पचति पचति, पुनः पुनः पाकं करोति इत्यर्थः। नित्यवीप्सयोः इत्यनेन द्वित्वं नित्यत्वे गम्यमाने नाम आभीक्ष्ण्यार्थे गम्यमाने। ततश्च भुक्त्वा भुक्त्वा खलु भोजनं कृत्वा कृत्वा इत्यर्थः अत्रापि तदेव आभीक्ष्ण्यार्थः अस्ति वा न वा इति आभीक्ष्ण्यसम्बन्धीनि उदाहरणानि उक्तानि। उदाहरणद्वयम् उक्तम्। एवमेव आभीक्ष्णसन्दर्भे किञ्चित् अस्माभिः जागरूकैः भाव्यम्। एतादृशं पौनःपुनिकः अर्थः यः अस्ति तं पुरस्कृत्य यदि द्वित्वं वक्तव्यं तर्हि क्रियापदं वा भवेत् अव्ययकृदन्तः शब्दः वा तत्र स्यात्, अव्ययकृदन्तं पदं वा तत्र स्यात् इति। तर्हि अत्र द्वित्वविषयकाः आधारभूताः केचन नियमाः अपि अस्माभिः ज्ञाताः। आभीक्ष्ण्य उदाहरणं द्वयमपि तत्र दृष्टम्। इतोपि अग्रे वयम् अग्रिमे पाठे वीप्सार्थस्य उदाहरणानि अपि द्रक्ष्यामः।
अद्यतनपाठः अत्रैव उपसंह्रियते। मङ्गलं कुर्मः। मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च द्विरुक्तप्रकरणस्यास्य प्रथमः पाठः अस्माकं क्रमे सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।